आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणालवेशि। नैतच्छठत्वं मम भावयेथाः क्षुधातृषार्ता जननीं स्मरन्ति। जगदम्ब विचित्रमत्र किं परिपूर्णा करुणास्ति चेन्मयि। अपराधपरम्परापरं न हि माता समुपेक्षते सुतम्। मत्समः पातकी नास्ति पापघ्नी त्वत्समानहि। एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु।